हरे कृष्ण माता जी, हरे कृष्ण सभी को। हरे कृष्ण प्रभु जी, साष्टांग दंडवत सभी को। हरे कृष्ण हरे जी। कृष्ण प्रभु जी। Now, whom do I make the co-host? Host have to go. प्रणाम। हरे कृष्ण माता जी। Whom do I make the host? Prabhu, you can make me Prabhu, please. Where is Netra? Raise your hand. Yes, Prabhu. Yes. Okay. Okay. My job is done, no? Okay. Take Thank care. you so much, Hare Prabhu. Krishna. Thank Hare you. Hare Krishna, Prabhu. Hare Krishna. Hare Krishna, Prabhu. Thank you so much. Hare Krishna, Dandavat pranams to all the devotees assembled here for the auspicious Ekadashi Shloka recitation of 700 shlokas from Bhagavad Gita. And all the reciters who have already registered and confirmed their recitation for the chapters, please rename according to your chapters and raise your digital hand accordingly. Hare Krishna, Chitra Mataji. Hare Krishna. I will start, Mataji. Yes, Mataji, please. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobishtam Stapitam Yena Bhutale Swayam Rupa Kadhamayam Dadati Swapadantikam. Vandeham Shri Guru Shri Yuta Pada Kamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यः वैष्णवेभ्यो नमो नमः। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन् इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे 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 राम राम हरे हरे। कृष्णा। गीता महात्म्यम्। गीता शास्त्रम् इदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुपदम् अवाप्नोति भयशोकातिवर्जितः। One who, with a regulated mind, recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities
based on fear and lamentation. गीताध्यायनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit geetamrita snanam samsaramalanashanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Anye Shastra Vistaraihi Yaswayam Padmanabhasya Mukha Padmad Vinashrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in the mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Hare Krishna. Bharatamrita sarvasvam Vishnu Vaktrad Vinishritam Gita Gangodakam Pitva Punarjanmana Vidyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of the Lord Vishnu, one will never take rebirth in this material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishado gavaha dogdha gopalanandanaha pato vatsa sudhir bhokta dugdam gitamritam mahat. All the Upanishads are like the cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf, and the beautiful nectar of the Gita is the milk, and the fortunate devotees of the fine theistic intellect are the drinkers and enjoyers of that milk. Ekam shastram devaki putra gitam eko devo devaki putra eva eko mantrastasya namani yani karmapyekam tasya devasya seva. There need be only one holy scripture, the divine Gita, sung by Lord Shri Krishna. Only one worshipable Lord, Lord Shri Krishna. Only one mantra, his holy names. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, which is devotional service unto that supreme worshipable Lord Shri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. Hare Krishna, Mataji, Dandavat Hare Pranams. Krishna. Thank you, Mataji. Hare Krishna. Now we will be starting with the shloka recitation from chapter 1. Vijay Kumari Mataji. Hare Krishna. Yes, Mataji, please. Om Namo Bhagavate Vasudevaya. Om Sri Krishna Paramatmane Namaha. Srimad Bhagavad Gita Pradhamodhyayaha Arjuna Vishada Yogaha. Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Samaveda Yulsavaha Mamaka Pandavashaiva Kimakurvada Sanjaya. Sanjaya Uvacha Drishta tu Pandavanikam Vyudham Duryodhanastada
आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैदां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथः। दृष्टकेतुचेकितान् काशीराजश्च वीर्यवान् पुरुजित् कुन्दिभोजश्च शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जया अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरण सर्वे युद्धविशारदाः। अपर्याप्तं तत् अस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेव अभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृथा पितामहः सिंहनादं विनद्योचे शङ्खं दद्मौ प्रतापवान्। तदशङ्गाश्च भैर्यश्च पणवानगगोमुखाः सहसैवापि हन्यन्त सशब्दस्तु मुलोऽभवत्। तदशेदर्हैर्युक्ते महती सनन्दने स्थितौ माधवा पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मधुः। पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीष्मकर्मा मृगोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। काश्यश्च परमेश्वासा शिखण्डी च महारथः दृष्टिद्युम्नो विराटश्च सात्यकिश्च अपराजितः। द्रुपदो द्रौपदेयाश्च सर्वस्य पृथ्वीपते सौभद्रश्च महाबाहो शङ्खान् दद्मु पृथक् पृथक्। सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथ्वीं चैव तुमुलो वेणुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवं युक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखदा सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेदान् कुरूनिति।
तत्र पश्य स्थितान् पार्थ पितॄन् अथ पितामहन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन् इदम् अब्रवीत्। अर्जुन उवाच दृष्टेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यते वेबधुश्च शरीरं मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे कांक्षितं नो राज्यं भोगा सुखानि च तैमे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्य पितरपुत्राः तथैव च पितामहाः मातुला श्वशुरा पौत्रा स्याला सम्बन्धिनस्तदा एतान् हन्तुम् इच्छामि घ्नदोऽपि मधुसूदन अभित्रैलोक्यराजस्य हेदो किं नु महीकृते निहत्य धार्तराष्ट्रान्न का प्रीतिस्य जनार्दन पापमेवाश्रये तस्मान् हत्वा एतान् आददायिनः तस्मान्नर्ह वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापादस्मात् निवर्तितं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्म सनातनः धर्मे नष्टे कुलं कुस्नम् अधर्मो अभिभवत्युदा अधर्माभिभवात् कृष्ण प्रदिश्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्म कुलधर्मा च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बद महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनम् उद्यताः यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तत्मे क्षेमतरं भवेत्। सञ्जय उवाच एवं मुक्तार्जुनसङ्घे रथोपस्थ उभाविशत् विसृज्य सशरं चापं शोकसंविघ्न मानसः। ओम तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः।
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Hare Hare. हरे कृष्णा। ओम श्री कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अद द्विविद्योऽध्यायः सांख्य योगः। संजय उवाच तं तदा कृपयाविष्टम् अश्नुपूर्णाकुलेक्षणं विषिदन्त इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्व कश्मलम् इदं विषमे समुपस्थितम् अनया दुष्टमस्वर्ग्यम् अभीतिहर अर्जुन। क्लैप्यम् अस्महं पार्थ नैदत्वव्युपपद्यते सूत्रं हृदय दौर्बल्यं त्यक्त्वोदिष्ट परन्दप। अर्जुन उवाच कथं भीष्ममहं सङ्गे द्रोणं च मधुसूदन इषिविप्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैश्यमभीकलोके हत्वार्थकामांसु गुरूनिहैव भुञ्जीय मोहान् रुधिरप्रदिक्तान्। न सैदत्वित्मक कदरन्न करियो यत्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः देवस्थिताः प्रमुखे तादराष्ट्राः। कार्बण्यदोषो महदः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेदाः। यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं चादिमां त्वां प्रपन्नम्। न हि प्रवक्ष्यामि ममावनुयात् यच्छोगमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसभस्ममृतं राज्यं सुराणाभिचाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्दप न योच्य इति गोविन्दं मुक्त्वा तूष्णीं बभूवः। समुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्त इदं वसः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादां च भाषसे कदासु न हतासुं च नानुशोषन्ति पण्डिताः। न ते भागं जादुनाशं न त्वं नेमे जनाधिभाग न चैव न भविष्यामः सर्वे वयमधः परम्। देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरा प्राप्तिर् धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यं तिदिक्षस्व भारत। यं हि न व्यदयत्येदे पुरुषं पुरुषर्षभ समदुःखं सुखं धीरं सोऽमृतत्वाय कल्पते। नासदो विद्यते भावक नाभावो विद्यते सदक उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अविनाशितु तद्विद्धि येन सर्वमिदं तदं विनाश अव्ययस्यास्य न कच्चित् कर्तुमर्हति। अन्धवन्द इमे देहा नित्यस्वोक्ता शरीरनः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत। ययेनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थ संकादयति हन्तिकम्
वाशांसि जीर्णानि यदा विहाय नवानि कृष्णादि नरोपराणि तदा शरीराणि विहाय जीर्णान् अन्यानि संयादि नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं सहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अचोष्य अच्छेत्योऽयमदाह्योऽयम् अक्लेत्यो शोषय एव च नित्यः सर्वहदस्थाणु अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अदच्चैनं नित्यजातं नित्यं वा मन्यसे मृदं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्युर्ध्रुवं जन्म मृदस्य च तस्मात् अपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमत्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवनाम् आचार्यवत् पश्यति कच्चितेनम् आचार्यवत् वदति तदैव सान्यः आचार्यवच्चैनमन्य शृणोति कृत्वाप्येनं वेद न चैव कच्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वदर्थममितावेक्ष्य न विगम्बुतुमर्हसि संयाति युक्ता श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यत्रुच्या सोपवन्नं स्वर्गद्वारमवाप्नुदं सुखिनः क्षत्रियाः पार्थ लभन्ते युक्तमीदृशम् अदचेत्त्वमिमं धर्म्यं शङ्करामं न गरिष्यसि ततस्पदर्थमं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययां सम्भावितस्य जागर्भिर्मरणादरिच्यते भयात्रणदु वरदं वंशन्ते त्वां महारथाः येषां च त्वं बहुमदो भूत्वा यासशिलावगम् अवाच्यवादां च बहून् वदिष्यन्ति तवाहिताः निन्तस्तव सामर्थ्यं तदो दुःखदरं नु किम् अदो वा प्राप्स्यसि स्वर्गं चित्वा वा भोक्ष्यसे महीम् तस्मादुदिष्ट कौन्तेय युक्ताय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ तदो युक्ताय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगोऽतिमां शृणु युक्त्या युक्तो यया पार्थ सर्वबन्धं प्रकाशसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महदो भयात् व्यवसायात्मिका बुद्धिरेकेः गुरुनन्दनः बहुशाखाह्यनन्दन्दाचात् बुद्धयो व्यवसायिनां यामिमां पुष्पितां वासं प्रभवन्त्य विभक्षितः वेदवादरदाग पार्थ नान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां दयाभकृदसेदसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया भेदा नित्रैगुण्यो भवार्जुन नित्वन्पो नित्य सत्वस्तो नित्योगक्षेम आत्मवान् यावानर्थ उदबाने सर्वदा संलुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानदः कर्मण्येवाधिकारस्ते
मा फलेषु कदाचन मा कर्म फलके दुर्भुर् देसङ्गोस्वकर्मणि योगस्थ गुरुकर्माणि सङ्गं त्यक्त्वा धनञ्जय सित्यो समो भूत्वा समत्वं योग उच्यते सूर्येण शबरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेदवगा बुद्धियुक्तो जहादीत उभे सुकृदुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि बलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा हरे यदा कृष्ण देवो हरे कृष्ण थैंक यू माताजी हरे कृष्ण जयलक्ष्मी माताजी हरे कृष्ण माताजी हरे कृष्ण यथा देमोह कलिलं बुद्धिर्व्यतिदरिष्यति तदा गन्धासि निर्वेदं शोधव्यस्य हृदस्य च श्रुति विप्रतिमन्नादे यदा श्रद्धायसि निश्चला समाधावश्चला बुद्धि तदा योऽहम् अवाप्स्यसि अर्जुन उवाच चिदप्रज्ञस्य का भाषा समाधिस्य केशव चिदति किं प्रभाषेत किम् आसीद वृजेगिदम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येव आत्माना दुष्टस्थित प्रज्ञस्तदोच्यते दुःखेषु अनुविक्नमना सुखेषु विगतस्पृह वीतराग भयक्रोधा चिदधीर्मुनिरुच्यते य सर्वत्राभिस्नेह तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते सायं कूर्मो अङ्गानिव सर्वचः इन्द्रियाणि इन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यभिहौन्तेय पुरुषस्य विभक्षिता इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तः आसीद मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु भजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिविभ्राट् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैः शरन् आत्मवैशैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिर्वर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चापवयदः शान्तिर अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरदां यन्मनोनु विधीयते तदस्य हरति प्रज्ञां वायुर्नावाम् इवाम्पसि तस्मात् तस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनः आपूर्यमाणाम् अचलप्रतिष्ठं समुद्रमाभा प्रविशन्ति यत्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विकाय कामान् यः सर्वान् उमाचरति स्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति
येषा भ्रामि स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थितित्वास्य अन्धकालेऽपि ब्रह्मनिर्वाणमृच्छति। श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा कृष्णा कृष्ण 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 हरे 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 राम राम हरे हरे राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे हरे राम राम हरे हरे राम राम हरे राम हरे राम हरे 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 राम हरे कृष्ण कृष्ण राम हरे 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 राम राम हरे राम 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 हरे। राम। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोज्यसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तत्एकं वद निश्चित्य येन श्रियोऽहम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैश्वर्यं पुरुषोऽश्नुते न च संन्यासनात् एव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणम् अपि यातु तिष्ठति अकर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचरः स उच्यते। यस्त्वेन्द्रियाणि मनसा नियम्यार्भते अर्जुन कर्मेन्द्रिय कर्म योगम अशक्त स विशिष्यते। नियतं कुरु कर्मत्वं कर्मज्यो यो ह्यकर्मणः शरीरयात्रा विचते न प्रसिद्धेयत् अकर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। सगयज्ञा प्रजा सृष्ट्वा पुरोवाचा प्रजापतिः अनेन प्रविशित्यध्वम् एषवोऽस्त्विष्टकामधुक् देवान् भावयतानेन तदेवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ। इष्टान् भोगानि वो देवाः रष्यन्ते यज्ञाभाविताः तैर्दतान् अप्रदायैभ्यः यो भुङ्क्ते स्तन एव सः। यज्ञाशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते तेष्वि अगं पापः ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञाद् भवति पर्जन्यः यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तायिताह यः अगायुरिन्द्रियारामः मोघं पार्थ स जीवति। यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्ययेव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्तः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः। तस्मात् अशक्त सततं
कार्यं कर्म समाचर अशक्तो ह्यचरन् कर्म परम् आप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहं येवापि सम्पश्यन् कर्तुम् अर्हसि यद्यत् आचरति श्रेष्ठः तद्दत् एव तरो जनाः स यत् प्रमाणं कुरुते लोकस्तत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन ननवाप्तम् अवाप्तव्यं वर्तयेव च कर्मणि यदि येऽहं न वर्तेऽहं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उच्छिदेयुर्इमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपाहन्याम् इमा प्रजाः शक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वां तथा शक्तः शिक्षुर्लोकसंग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारा विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहः गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नाविदो मंदान् कृत्स्नभिन्न विचालयेत् मयि सर्वाणि कर्माणि संन्यास्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगताज्वरः यमे मतं इदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो नासूयन्तः मुच्यन्ते तेऽपि कर्मभिः यत्वते अभ्यसासुवन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् अशेषतः सदृशं चेष्टते त्वस्यः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियायेन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवसम् अगच्छेत् तौ ह्यस्य परिपत्तिनौ श्रेयान् स्वधर्मो विगुणग परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केनो प्रयुक्तोऽयं पापं चारति पुरुषः अनिच्छन् अपि वाष्णेय बलादीव नियोजितः श्री भगवान् उवाच काम एष क्रोध एषः रजो गुणसमुद्भवः महासनो महापाप्मा विद्यायेनम् इह वैरिणम् धूमेनाव्रियते वाणिः यथादर्शो मलेन च यतोल्बेनावृतो ग्रभस्सः तथा तेनिदम् आवृतं ज्ञानं येतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्प्रूनेनातेन च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठात्नाम् उच्यते एतैर्विमोह्यते येषः ज्ञानम् आवृत्य देहिनम् तस्मात् त्वम् इन्द्रियान् आदौ
यं यभरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञानं नाशनम् इन्द्रियाणि परान् आहुः इन्द्रियेभ्य परं मनः मनसस्तु परबुद्धिः यो बुद्धे परतरस्तु सः एवं बुद्धे परं बुद्ध्वा आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे राम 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 हरे राम हरे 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 कृष्ण हरे राम हरे कृष्ण। Hare Krishna Prabhuji. अथ चतुर्थ अध्याय श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययं वस्वान् मनवे ग्राह मनुः इक्ष्वाकवे अब्रवीत् एवं परंपरा प्राप्तं त्वं राजऋषिः विदुः सकालेन महता योगो नष्टः परन्तप स एवायं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तः असि मे सखा च इति रहस्यं हि एतत् उत्तमम् अपरं भवतो जन्म परं जन्म स्वतः कथम् इति विजानीयां त्वम् आदौ प्रोक्तवान् इति बहुति मे व्यतीतानि जन्मानि तव अर्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजः अपि मन अव्ययम् आत्मा भूतानाम् ईश्वरः अपि मन प्रकृतिं स्वाम् अधिष्ठाय समं भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एव यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म न एति मामेति स अर्जुन वीतराग भय क्रोधा मन्मया मामुपाश्रिता बहवः ज्ञान तपस्या पूता मद्भाव आगताः ये यथा मां प्रपद्यन्ते तान् तथैव भजाम्यहम् मम वक्रम अनुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं युजन्ते इह देवताः क्षिप्रं हि मानुषे लोके सिद्धि भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य अकर्तारम् अपि मा विधि अकर्तारम् अव्ययम् न माम कर्माणि लिम्पयन्ति न मे कर्मफले ईश्वरः इति मा यो अभिजानाति कर्म स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात्तमेव पूर्वेतरं कृतं किं कर्मं किम् अकर्मत् इति कव्यः
तत्र मोहितः तत्तते कर्म प्रवक्ष्यामि यत् ज्ञात्वा मोक्ष्यसे अशुभात्। कर्मणो हि अपि बोधव्यं च विकर्मण अकर्मणः च बोधव्यं गहना कर्मणः गति। कर्मणि अकर्म यः पेश्यते अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कर्मकृत्। यस्य सर्वे समारंभा काम संकल्प वर्जिताः ज्ञान अग्नि दग्ध कर्मणां तम पंडितः बुद्धाः त्यक्त्वा कर्मफलाम् असंगम नित्यत्वं निराश्रयः कर्मणि अभिप्रवृत्तिः अपि एव किंचित् करोति सः। निराशीः यत् चित आत्मा त्यक्त्वा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन् न आप्नोति क्लेशम्। यद् छाल लाभः संतुष्टः द्वन्द्व अतीतः विमत्सरः समः सिद्धोः असिद्धोः च कृत्वा अपि न निबध्यते। संगस्य मुक्तस्य ज्ञान अवस्थित चेतसः प्रज्ञायः आचरतः कर्म समग्रं प्रविलीयते। ब्रह्म अर्पणं ब्रह्म हवि ब्रह्म अग्नोः ब्रह्मणा ह्युति ब्रह्मा एव तेन गन्तव्यं ब्रह्मा कर्म समाधिना। दैवम् एवं अपरे यज्ञं योगिनः पर्युपासते। ब्रह्म अग्नोः अपरे यज्ञं यज्ञेन एव उपजिह्यति। श्रोतादीनि इन्द्रियाणि अन्ये संयम अग्निषु जुह्यति। शब्द आदीनि विषयान् अन्ये इन्द्रिय अग्निषु जुह्यति। सर्वाणि इन्द्रियाणि कर्माणि प्राण कर्माणि च अपरे आत्मसंयम योग अग्नौ जुह्यति ज्ञानदीपते। दिव्य यज्ञ तप यज्ञ योग यज्ञाः तथा अपरे स्वाध्याय ज्ञान यज्ञाः च यत्यः संशित व्रताः। अपाने जुह्यति प्राण प्राणे अपानम तथा परे प्राणपानागति ऋद्ध्वा प्राणायाम प्राणायाम अपरे नितः प्राणान् प्राणेषु जुह्यति। सर्वे एति यद्विद्यः यज्ञ क्षिप्यति कल्मषः यज्ञशिष्ट अमृतभुजः यान्ति ब्रह्म सनातनम्। अयं लोकः अस्ति अयज्ञस्य कुतः अन्य कुरु सततम्। एवं बहुविद्याः यज्ञाः वितताः ब्राह्मणाः मुखे कर्मजान् विधि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमाण यज्ञात् ज्ञान यज्ञः परन्तपः सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्यते। तत् विधि प्रणिपातेन परम प्रशेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वः दर्शिनः। यत् ज्ञात्वा न पुनः मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषाणि द्रक्ष्यस्य आत्मनि अशेष मयि अपि चेदसि पापेभ्यः सर्वेभ्यः कृततमः सर्वं
ज्ञानप्लवेन एवं वर्जनं संतरिष्यसि यथा इधांसि समिधिः अग्निः सात कुरुते अर्जुन ज्ञान अग्निः सर्वकर्माणि भस्मसात कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत् स्वयं योग संसिदः कालेन आत्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः सत्ययन् इन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति अज्ञः च अज्ञदान च संशय आत्मा विनश्यति न अयं लोकः अस्ति न परः न सुखं संशय आत्मनः योग संन्यासात् कर्मणां ज्ञान संचित संशयम् आत्मवन्तं न कर्माणि निवदति धनंजय तस्मात् अज्ञान संभूत हित स्थम अस्ना आत्मनः छित्त्वा एनं संशयं भो योगम अतिष्ठ उत्तिष्ठ भारत ओम तत्सविति श्रीमद्भागवत गीता उपनिषदसु ब्रह्म विद्यायाम योग शास्त्रे श्री कृष्ण अर्जुन संवादे ज्ञानम कर्म संयम संन्यास योग नाम चतुर्थ अध्याय हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे हरे राम हरे राम कृष्ण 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 हरे राम हरे राम Hare Krishna, Shila Mataji. Please unmute yourself. Hare Krishna, Kalpana Mataji. Yes, Mataji. Can you please recite chapter 5, Mataji? The reciter is not able to unmute. Yes, Mataji. Thank you, Mataji. Hare Krishna. Hare Krishna. 1 minute, Mataji, please. Sure, Mataji. A quick announcement for all the devotees assembled. Hare Krishna. Yeah, Mataji. Just a minute, Mataji. And we are getting few messages asking for, like, can I recite in this Gita recitation on Ekadashis? Yes, all the devotees will be given a chance. Prior to that, you'll have to register from the link which will be shared in the WhatsApp groups. Please do that. Hare Krishna, Mataji. Please start. Hare Krishna, Mataji. Om Shri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Atha Panjamodhyayaha Karma Sannyasa Yogaha Arjuna Uvacha Sannyasam Karmanam Krishna Punaryogancha Samsasi Yatresya Yedayorekam Tanme Brogi Sunischitam Sri Bhagavan Uvacha Sannyasa Karma Yogacha Nisseyasa Karavugau Tayostu Karma Sannyasat Karma Yogo Visisyate Yeyasya Nitya Sannyasi Yona Dreshti Nakangshasi Nidvanto Himaka Bhavo Sugam Bandha Pramuchyate Sankhya Yoga Pradakvala Pravadanti Na Panditaha Yegamapyasti Tat Samyak Upayodvindate Palam Yat Sankhya Prapyate Sthanam Tatyohara Vigamyate Yegam Sankhyacha Yogacha Yapashyati Sapashyati Sannyasastu Mahabhavo
दुःखमाप्तु मया गतः योगयुक्तो मुनिर्ब्रह्म नस्रेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिक्रन् अंसन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् कृष्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिमाम्पसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुगं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानं येषां नासिदमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम् तत्पुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्दोषकल्मषाः विद्या विनय संपन्ने ब्राह्मणे कवि अस्तिने सुनिचैव स्वभागे च पंडिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं ये समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रकृश्चेत् प्रियं प्राप्य नोत्विजेत् प्राप्य साप्रियम् स्थिरबुद्धिः सम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पश्येत् प्रसक्तात्मा विन्दत्यात्मनि यत् सुखम् स ब्रह्मयोगं युक्तात्मा सुगमक्षयमश्नुते ये हि सम्पर्शजा भोग दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न ते सूरमते बुधः शक्नोति यत् सोढुं प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः स सुखी नरः योऽन्तःसुर्गोरामः तथान्तर्ज्योतिरेव सः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यदात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यदीनां यदसेदसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुषैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यर्थसारिणौ यतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायणः विगते च भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां
ज्ञात्वा मां शान्तिमृच्छति। ॐ तस्यदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरिः ओम् तत्सत्। हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे राम हरे राम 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 हरे हरे। हरे कृष्णा माता जी। जी माता जी, म्यूट किया जाए। माता जी सुनाई दे रहे हैं माता जी आपका आवाज। तो वीडियो नहीं आ रहा है। कोई परवाह नहीं है माता जी। अच्छा, ऐसे ही गाएं। आवाज आ रही है माता जी? हाँ माता जी बिल्कुल ठीक है। हरे कृष्णा सभी को। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निरचाक्रियः यं सन्न्यासमिति प्राहुर् योगन्तं विद्धि पाण्डव न ह्यस्यन्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्ममनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मानो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य यैवात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्तद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाय स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचै चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समङ्काय शिरो ग्रीवन् धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रामं स्वनं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीर ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तो युक्तयासीत मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाण परमां
मत्संस्थामधिगच्छति नात्यश्नतस्तु योगिस्त न चैवान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो निष्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्क्ते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामांश् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्तो नियम्यैतद् आत्मन्येव वशन्येत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखे बब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वै च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितं स्थिरां चञ्चलै मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्री भगवानुवाच असंशयं महाबाहो मनो दुरनिग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो
योगाच्चलितमानसः अप्राप्य योग संसिद्धिं कांगतिं कृष्ण गच्छति कच्चिन्नो भय छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढ़ो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्य संशयस्यास्य चेता न ह्युपपद्यते। श्री भगवानुवाच पार्थ नैवेह नामुत्र विनाशस्य तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धि संयोगं लभते पौर्वदेहिकं यतते च ततो भूयस् संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य सप्त ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओम तत्सदिति श्री भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे आत्म संयम योगो नाम षष्ठोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम हरे राम हरे कृष्णा माता जी। हरे कृष्ण माता जी। हरे कृष्ण सभी को। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्री भगवानुवाच मय्यसक्त मनः पार्थ योगं युज्यन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तृच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वाक्ष्याम्य शेषतः यज्ञात्वा नेह भूयोऽन्य ज्ञातव्यं वसिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायु खम मानो बुद्धिरेव च अहंकार इति यं मे भिन्नः प्रकृतिरष्टधा अपरेमितस्त्वन्याम प्रकृतिम विद्धि मे परां जीवभूतां महाबाहो एदं धार्यते जगत् यत्योनीन भूतानि सर्वाणि तुपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किंचित् अस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणायु रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशि सूर्यो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु पुण्यो गन्धः पृथिव्यायां
तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्वसु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमताम् अस्मि तेजस्तेजसुनाम्यहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामो अस्मि भरतृषभ एव चैव सात्विका भावा राजसास्तास्माश्च मत्त एवेति तान् विद्धि नातं तेषु ते मयि त्रिभिर्गुणमयैर्भावे रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते नामां दुष्कृतिनो मूढा प्रपदन्ते नराधमाः माया प्रतिज्ञाना आसुरं भावम् आश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुतार्थी ज्ञानी च भरतृषभ तेषां ज्ञानी नित्युक्त एक भक्तिर्वशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मेव मे मतम् आस्थिता सायुक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति सा महात्मा सुदुर्लभा कामस्तैर्ज्ञाना प्रपद्यन्ते देवताः तं तं नियमास्थाय प्रकृतया नियताः स्वया यो यो यां तनुं भक्तः श्रद्धयायुर्जितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विद्धाम्यहम् सा तया श्रद्धयायुक्तस्य धनी महीपते लभते चातः कामन् एव विहितानि तानि अन्त्यवत्तु फलं तेषां तद्भवतल्पमेधसां देवान् देवयजो यान्ति तद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते माम बुद्धयः परं भावं जानन्तो मम व्यायमत्तमम् नाहं प्रकाशा सर्वस्य योगमाया समावृता मूढोऽहं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यवाणी च भूतानि माम तु वेद न कश्चन इच्छादेश समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिमुक्ता भजन्ते माम दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विधि कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तसचेतसाः ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषदु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवान ज्ञान योग नाम सप्तमोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे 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 राम हरे राम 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 हरे हरे
ॐ श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षर ब्रह्मयोगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संनितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्य सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमेवेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो यदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदिरुध्य च मूर्ध्न्याधायात्मनः प्राणः स्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतश्चेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे
परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं तत्यत्र काले आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम राम हरे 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 राम हरे राम। ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ नवमोऽध्यायः। श्री भगवानुवाच इदन्तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञत्वा मोक्षसे शुभात् राजविद्या राजपूजं पवित्रमिदमुत्तमम् प्रत्याक्षावगमनं धर्म्यं सुखं कर्तव्यमव्ययम् अश्रद्धानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमाननिवर्तन्ते संसारवर्त्मनि मया तत्मिदं सर्वं जगद्व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्न तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभिन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्य उपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं तामवष्टभ्य विसृजामि पुनः पुनः भूतग्रामिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि न वदन्ति धनञ्जय उदासीनवदासीनम् असक्तं कर्मसु मयाध्यक्षेण प्रकृतिः सैवते सूयते सचराचरम् हेतुहानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोक्षामो कर्माणो
मोहाज्ञानात् चेतसः राक्षसी मातुनीं चैव प्रकृतिं मोहिनीं वशिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यन्न मनसो यात्वा भूतादिमव्ययम् सततं कीर्तयन्तो माम् तन्तश्च द्रव्रतः नमश्चन्तश्च माम भक्तया नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये ततो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कृष्णहं यज्ञस्तथाहं हमौषधम् मन्त्रोऽहं हमेवाज्यम् अहम् अग्निहं हुतम् पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार साम्य यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् तव प्रलयस्थानं विधानं बीजमव्ययम् तपाम्यहं वर्षन् मृत्युजामि च अमृतैः च मृत्युश्च सत्यच्चावर्जुन तै विद्या मामुतोमुपापपूतपापा यद्वै दृष्ट्वा सद्गतिं प्रार्थयन्ति ते पूर्णमासादिसुरेन्द्रलोकम् अश्नन्ति दिव्यान्तिदेव भोगा ते तं भुक्त्वा सर्वलोकं विशालं क्षीणे पूर्णे मर्तलोकं विशन्ति एवं तै धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यश्चान्त्यन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् एकन्यदेवता भक्ता जन्ते श्रद्धान्वितः तेऽपि मामेवि कौन्तेय जन्ते विधिपूर्वकम् अहं हि सर्वज्ञानां भोक्ता च प्रभुरेव च न तु मां विजानन्ति ते नातश्च मचवन्ति ते यान्ति देवव्रता देवान् यान्ति पितृव्रतः भूतानि यान्ति भूते च यान्ति मर्त्यादिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तियुपहृतम् अस्नामि कृतात्मनः यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् पश्यसि कौन्तेय तत् पुरुषमदर्पणम् शुभाशुं फलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा मुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽसि न प्रियः ये भजन्ति तु मां भक्तया मयि तेषु चाप्तम् अपि चेत् शुद्राचारो अस्ति मामनन्यभाक् साधुरेव सर्वं तभ्रस् न सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शान्ति निगच्छति ओन्ते प्रतिजानीहि तमे भक्तः प्रणश्यति मां हि पाठितपाशित एतस्य पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं मम पुनर्ब्राह्मणा पूर्णया पुत्रा राजश्रेयसस्तथा अनित्यं सुखं रूपं मम तां भजस्त्वं मां मन्मना भवमद्भक्तो मत्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायण ॐ तत्सदित् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजयोगो नाम नवमोऽध्यायः ओम श्री कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 राम हरे हरे कृष्ण हरे कृष्ण Hare Krishna Mataji. Please unmute. ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः। श्री भगवानुवाच
भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगानाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजम् अनादिं च वेत्ति लोकम् अमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभ्यम् एव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव प्रतिविधाः महर्षयः सप्त पूर्वे सत्वारो मनवस्तथा मद्भावा मानसा ज्ञाताः येषां लोक इमा प्रज्ञाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवोः मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसंविताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषाम् एवानुकम्प्यार्थम् अहं ज्ञानं जं तमः नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वताः अर्जुन उवाच परं ब्रह्मा परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्याम् आदिदेवम् अजं विभुम् आहुस्त्वां पृच्छ सर्वे देवर्ष नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वम् एतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् यत्तिं विदुर्देवानदानवाः स्वयम् एवात्मनात्मानं वेत्थं त्वं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषन दिव्या ह्यात्मा विभूतयः याभिर्विभूतिभिर्लोकान् उमात्स्वं व्याप्य तिष्ठसि कथं विद्याम् अहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथं तृप्तिः शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या हृत्या विभूतयः प्रधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूतास्य स्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च
आदित्यानाम् अहं विष्णुः ज्योतिषां रविरम् अंशुमान् मरुताम् अस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वेत्तिष्ठो यक्षरक्षसां वसुनां पावकश्चास्मि मेरु शिखरिणाम् अहं पुरोधसां च मुख्यां मां विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगरहं गिराम् अस्मयेकम् अक्षरं यज्ञानं जपयज्ञेऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवस्मश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधृक् प्रजनश्चास्मि गन्धर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसाम् अहं पितृतर्नामर्यमा चास्मि यमसंयम् अताम् अहं प्रह्लादश्चास्मि दैत्यानां कालकल्यतम् अहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशास्त्रभृताम् अहं झषाणां मकरश्चास्मि रथोत्तसाम् अस्मि जाह्नवी सर्गाणाम् आदिरश्च मध्यं चैवाम् अहम् अर्जुन अध्यात्मां विद्यानां वादप्रवदताम् अहम् अक्षराणाम् अहङ्कारोऽस्मि द्वन्द्वसमास्मिकस्य च अहम् एवाक्षयकालः धाताम् अहं विश्वतोमुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाक्च नारीणां स्मृतिर्मेधा धृति क्षमा बृहत्सां तथा साम्नां गायत्री छन्द्रसाम् अहं मासानां मार्गशीर्षं मृतूनां कुसमाकरः धृतं चलयतामस्मि तेजस्तेजस्विनाम् अहं जयोऽस्मि व्यवसौद्योऽस्मि सत्त्वं सत्त्ववताम् अहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं व्यासः कवीनाम् उशना कविः दण्डो दमयतोमस्मि
नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवातम् अहं यच्चापि सर्वभूतानां बीजं तत् अहम् अर्जुन न तर्जस्मि विना यत्यान्यमया भूतं चराचरम् नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तु तुच्छेषत प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमद् ऊर्जितम् एव वा तत्तदेवावगच्छत्वं मम तेजोंशं सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टिभ्याम् इदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम हरे राम राम। Hare Krishna. Surabhi Mataji. റെഡിയാണ് മാലജി. ഒന്ന് വീഡിയോ ബാക്കിലേക്ക് പോയി. മാതാജി ഒന്ന് വെയിറ്റ് ചെയ്യണേ. അച്ചാടെ മാതാജി. സൈറ്റ് ബാക്കിലേക്ക് പോയി. ശരി മാതാജി, കറക്റ്റ് ആയോ? ഞാൻ സൗണ്ട് കറക്റ്റ് ആയോ? ആ മാതാജി, എന്താ ശരി. ഹരേ കൃഷ്ണ. ഓം അജ്ഞാനതിമിരാന്ധസ്യ ജ്ഞാനജ്ഞാനശലാകയാ ചക്ഷുരുന്മീലിതം യേന തസ്മൈ ശ്രീഗുരവേ നമഃ. ശ്രീചൈതന്യമനോഭീഷ്ടം स्थापितं येन भूतले स्वयं रूपः कथा मह्यं ददाति सोपतान्तिकम्. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेशा गोपिका कान्त राधा कान्ता नमोस्तुते. तप्त कांचन कृष्णा माताजी, मंगलाचरण स्टार्टिंग पे हुआ है अभी, चैप्टर 11 से स्टार्ट. माताजी अध्यायं 11 विश्वरूपम अर्जुन उवाच. श्लोकम 36 to 46. अर्जुन उवाच. ताने ऋषिकेशात्तवा प्रकीर्त्या जगत् प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति चासिधसद्गः. कस्माच्चातेन नमेरन्महात्मन् गरीयसे ब्रह्मणो अप्याधिकर्त्रे अनन्ता देवेशा जगन्निवासा त्वमक्षरं सदा सतत्परं यत्. सखेदि मत्वा प्रसभं यदुक्तं हे कृष्णा हे यातवा हे सखेदि. चैप्टर 1 फर्स्ट ऑफ माताजी. अतः एकदशोऽध्यायः. अर्जुन उवाच. फर्स्ट वर्स. മാതാജി 11ാമത്തെ ചാപ്റ്ററിൽ ഏത് ശ്ലോകം വായിക്കണ്ടേ? एक श्लोक माताजी. മുതൽ ശ്ലോകം വായിക്കണം. ഓ ശരി.
विश्वरूपम् अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संचितं यत्त्वयोक्तं वजस्तेन मोहो अयं विगतो मम. ഇനി തുടങ്ങാം അല്ലേ മാതാജി? സ്റ്റാർട്ടിങ് 36 ശ്ലോകം ശരിക്കും വായിക്കുന്നുണ്ട് ഇപ്പോ. വായിച്ചോളൂ. ശരി. ഇനി കണ്ടിന്യൂ ചെയ്യാലോ? കണ്ടിന്യൂ ചെയ്യും മാതാജി. മുഴുവൻ വായിക്കണം കേട്ടോ. ഫുള്ള് വായിക്കണോ? പറഞ്ഞിട്ടുണ്ടല്ലോ അതുപോലെ 11 മുഴുക്ക വായിക്കണം. ശരി ശരി. ഓക്കെ ഓക്കെ. ഭവാപ്യായൗ ഹി ഭൂതാനാം ശ്രുതൗ വിസ്തരോഷമയാ തത്വഃ കമലപ്രത്രാക്ഷ മഹാത്മ്യമപി ചാവ്യയം. एवमेतत् यथार्थात्मानं परमेश्वरा द्रष्टुमिच्छामि ते रूपमैश्वर्यं पुरुषोत्तमा. मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वरा ततो मे तं दर्शयात्मानमव्ययम्. पश्य श्री भगवान् उवाच पश्य मे पार्थ रूपाणि शतशो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च. पश्यादित्यान् वसून् रुद्रा नशिन्यो मरुदस्तथा बहून्यादृष्टपूर्वाणि पश्याश्चर्याणि भारत. इहैगस्तं जगत्कृत्स्नं पश्चात्या सचराचरं मम देहे गुडाकेशा यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वर्यम्. एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वर्यम्. अनेकवक्त्र नयनमनेकाद् अद्भुत दर्शनम् अनेकाद् दिव्याभरणं दिव्यनेकेध्याता आयुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवामनन्दं विश्वतोमुखम्. दिवि सूर्यसहस्रस्य भव्ये दुःखपदुत्थिता यदि बाहा सद्यश्री सा स्याद्भासस्तस्य महात्मनः. तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तथा. ततः सा विस्मया विष्णो हृष्टरोमाधनं चयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत. पश्यामि देवांस्तव देवादेः सर्वांस्तथा बुधा विशेषसङ्खान् ब्रह्माणमीशं कमलासनस्थं ऋषींशान् अनेकबाहूधरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्तवाधिं पश्यामि विश्वेश्वरा विश्वरूपा. किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्त्रं पश्यामि त्वां दुर्निरीक्ष्यं समन्धा दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वता धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे.
अनाथिमध्यान्धमनन्धवीर्यमनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुदाश्च स्वतेजसा विश्वमिदं तबन्धम् द्यावाप्यधिव्योरिधमन्धरं हि व्याप्तं त्वयैकेन दिश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचित् भीताः प्राच्चलयो गृह्णन्ति स्वस्ति त्वा महर्षि सिद्धसङ्घाः स्तुतिवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वा अश्विनौ मरुदश्च शोष्मा पश्यां गन्धर्वा वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बाहुरूपातं बहुदूरं बहुद्रंष्टकराळं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभः स्पृश्यं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिम्ना वितामि शमं च विष्णो द्रंष्टकराळानि च ते मुखानि दुष्टैवाकालानलसन्निभानि दिशो न जाने न ललभे च शर्मा प्रसीता देवेशा जगन्निवासा अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालासङ्घैः भीष्मो द्रोणः सूतपुत्रास्तथासौ सहास्मदीयैरभियोत्थमुख्यै वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्रकराळानि भयानकानि केचिद्विलनग्नादशानन्धरेषु सदृंश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो अभ्युवेकाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगः लेलिहिस्यग्रासमानः समन्ता लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिराप्यूर्य जगत्समग्रं वासस्तवोग्रांः प्रतपन्ति विष्णु आज्ञाहि मे को भवानुग्ररूपो नमो अस्तु ते देवावर प्रसीता विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं कालो अस्मि लोकक्षयाकृत् प्रवृत्तो लोकान् समाहर्तुमिह प्रवृत्तः हृद् अपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनिकेषु योत्ताः तस्मात् त्वमुत्तिष्ठ यशो लभस्सः जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धं मय्यैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तत्यान्यानपि योद्धवीरान् मया हतास्तुं जहीमां वृधिष्ठा युधि सहाजेतासि रणे सपत्नान्
एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णां सद्गतं भीतभीतिः प्रणम्य। अर्जुन उवाच स्थाने हृषीकेशात् तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसद्गः। कस्माच्च तेन न मेरन्महात्मन् खरीयसे ब्राह्मणो अप्याधिकर्त्रे अनन्तादेवेशा जगन्निवासा त्वमक्षरं सथा सतत्परं यत् त्वमादिदेवः पुरुषः पुराण त्वमस्य विश्वस्य परं निधानं वेत्ता असि वेद्यं च परं च धाम त्वया तथं विश्वमनन्तरूपा वायुर्यमो अग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रापितामहश्च नमो नमः ते अस्तु सहस्रकृत्वाः पुनश्च भूयो अपि नमो नमस्ते नमः पुरस्तात् तदा पृष्ठस्ततस्ते नमो अस्तु ते सर्वदा एव सर्वाम् अनन्तवीर्यमिधा विक्रमस्त्वं सर्वं समाप्नोषि ततो असि सर्वः सखेति मत्वा प्रसभं यथुक्तं हे कृष्ण हे यादव हे सखेति अचानता महिमानं तवेतं मया प्रमादात् प्रणयेन वा अपि यच्च वः सार्थमसत्कृते असि विहारशय्यासन भोजनेषु एको अथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्स्मो अस्त्य पृथिक्कः कुतो अन्यो लोकत्रये आप्यप्रप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहीशमहमीशमीढ्यं पितेवा पुत्रस्य सखेव सख्युः प्रियः प्रियार्हसि देव सोढुम् अदृष्टपूर्वं हृषितो अस्मि दृष्ट्वा भयेन च प्रवृद्धितं मनो मे तथैव मे दर्शया देवरूपं प्रसीदा देवेशा जगन्निवासा किरीटिनं गदिनं चक्रहस्ता मिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्री भगवान् उवाच मया प्रसन्नेन तवार्जुनेतं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वधनेन दृष्टपूर्वम् न वेदयज्ञाध्याय नैर्नाथानैर्न च क्रियाभिर्न तपोभिरुग्रैः एव रूपः शक्या अहं नृलोके द्रष्टुं त्वधन्येन कुरु प्रवीरा मा देव्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमित्यक्ममेधं व्यापेतभिः प्रीता मनाः पुनस्त्वं तथैव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्तो
स्वकं रूपं दर्शयामास भूयः आश्वासायमासाच्च भीतमेनं भूत्वा पुनः सौम्यवपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्री भगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देव अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपस्तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वदन्याय शक्य अहमेवं विधो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप। मत्कर्म कृन्मत्परमो मद्भक्तः सङ्घवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। श्रीकृष्ण संवादे अध्यायम् इति सम्पूर्णः। हरे कृष्ण हरे राम हरे राम हरे कृष्ण हरे राम राम राम। हरे कृष्ण विजय कुमारी माता जी। Hare Krishna Mataji. Mataji, can you recite chapter 12, Mataji? Yes, Mataji. Please start, Mataji. 1 minute, Mataji. I will come. Sure, Mataji. Hare Krishna Mataji. Om Shri Guru. Hare Krishna Mataji. Om Shri Gurupyo Namaga. Om Shri Krishna Paramatmane Namaga. Ada Srimad Bhagavad Gita. Ada Dvadasotyāyaga Bhakti Yogaga Arjuna Uvacha Evam Sadada Yuktaye Bhaktasvam Paryupasade Epchapyakshara Mavyaktam Desham Ke Yoga Vittamaga Vittamaga Sri Bhagavan Uvacha Maya Vesya Mano Yomam Nitya Yukta Ubhasate Shraddhaya Parayo Vetas Teme Yukta Tama Mataha Etvakshara Mani Teshyam Avyaktam Paryubhasate Sarvaktrakam Achinyam Cha Kudastha Machalam Dhruvam Sanniyam Yendriya Kramam Sarvatra Samabuddhayata Te Prapnupandi Mameva Sarvapuda Iderataha Kleso Tigadarastesham Avyakta Sakta Sedasam Avyakta Hi Gadir Dukkam Dega Vatpir Avapyate Ed Sarvani Karmani Mai Sannayasya Matparaha Ananyenaiva Yokena Mam Tyayanta Ubhasate Desham Agam Samuddhatta Matyu Samsara Sagarat Bhavami na Sirat Partha Maya Vesida Sedasam Maya Mayeva Mana Atatsva Mayi Buddhim Niveshaya Nivasishyasi Mayeva
अद ऊर्ध्वं न संशयः अद चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यास योगेन ततो माम् इच्छाप्तुं धनञ्जय अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव मदर्थम् अभिकर्माणि कुर्वन् सिद्धिं अवाप्स्यसि अदैतत् अप्य सक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्म फलत्यागं तद गुरु यदात्मवान् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागस् त्यागात् शान्तिरनन्तरम् अत्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्ट सततं योगी यदात्मा दृढनिश्चयः मय्यर्पित मनोबुद्धिर् यो मद्भक्तसमो प्रियः यस्मान्नोत्विजते लोको लोकान्नोत्विजते च यः हर्षामर्ष भयोद्वेगैर्मुक्तो य च समे प्रियः अनपेक्ष सुशीदक्ष उदासीनो कदप्यदः सर्वारंभ परित्यागी यो मद्भक्त समे प्रियः यो न इष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान् य समे प्रियः सम सौत्रौ शत्रौ च मित्रे च तदा मानापमानयोगो शीतोष्ण सुख दुःखेषु समसंग विवर्जितः दुल्य निंदा स्तुति मौनी संतुष्टो यो न केनचितो अनिकेत स्थिरमतिर् भक्तिमान् मे प्रियो नरः एतु धर्मामृतम् इतं यदोक्तं पर्युपासते श्रद्धादाना दाना मत्परमा भक्तास्तेतीव मे प्रियाणाम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे भक्ति योगो नामक द्वादशोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे राम हरे राम राम हरे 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 कृष्ण हरे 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 राम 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 कृष्ण हरे कृष्ण कृष्ण हरे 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 कृष्ण हरे राम हरे कृष्णा कुमुद माता जी। कुमुद माता जी। हरे कृष्णा शारदा माता जी। हरे कृष्णा माता जी। माता जी, can you please chapter 13? Yeah. ओम श्री कृष्णाय परमात्मने नमः। अदत्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तत्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च योत्यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषसुखं दुःखं सङ्घूतश्चेतनाधृतिः। एतत्क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं धैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च। जन्म मृत्युजरा व्याधि
दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन संसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वत्र श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरञ्च चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य वेष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादिवुभावपि विकारांश गुणांश्चैव विद्य प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य तदसद्योनिजन्मसु उपद्रष्टानुमन्ता च हर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः यवेतं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वधा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेव मजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् संजायते किञ्चित् तत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति ततः एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मामव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते
यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च यो विदुर्यान्ति ते पराम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण हरे कृष्ण राम हरे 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 राम राम हरे राम हरे राम हरे राम हरे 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 राम हरे हरे राम राम हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे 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 राम हरे राम हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे हरे। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदै ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः याः तासां ब्रह्महत्योनिरहं बीजप्रदः पिता। सत्वं रजस्तम इति गुणा प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। रजो रागात्मकं विद्धि तृष्णासंगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत। लोभ प्रवृत्तिरारम्भः कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तं विदां लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसंगिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते।
अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथञ्चैतां स्त्रीन् गुणान् अतिवर्तते। श्रीभगवानुवाच प्रकाशै च प्रवृत्ति च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टास्म काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारंभ परित्यागी गुणातीतः स उच्यते मायि च यो व्यभिचारेण भक्ति योगेन सेवते स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 राम हरे कृष्ण कृष्ण हरे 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 राम राम। हरे कृष्णा अमिता माता जी। अमिता माता जी हरे कृष्णा। हरे कृष्णा चित्रा माता जी। Hare Krishna. Yeah, I can pick it up. Hare Krishna. थैंक यू माता जी। Om Hare Krishna. Om Shri Paramatmane Namaha. अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलं मदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य प्रपर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रशस्तास्तस्य शाखा गुणप्रवृद्धविषय प्रवालाः अधश्च मूलान्यन् अनुसन्तातानि कर्मानुबन्धीनि मनुष्यलोके न रूपम् अस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थं येनं सुविरुद्धमूलम् असङ्गशस्त्रेण दृढेन चित्वा। ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तम् एव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृष्टं पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्यविनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदम् अव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांसो जीवलोके जीवभूता सनातनः
मनश्शास्त्राणि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत् अवाप्नोति न चाप्युत्क्रमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयत् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्रहणम् एव च अधिष्ठाय मनश्चायं उपसेवते युक्तमन्त्रं वापि भुञ्जान. Hare Krishna. Mataji, the reciter has joined back. Okay. Can we give the chance to? Yes, Mataji. Hare Krishna, Amita Mataji. Hare Krishna. Hare Krishna, Mataji. Yes, Mataji, please continue. Utkramantam stitam vape punjanam va gunanvitam vimodhananupashyanti pasyanti jnanachakshupaha yatanto yoginaschainam pasyantyatminyastim yatanto prakritatmano nainam pasyanta chetasaha yada dityaganam Visto matasmatirjanamapohanam Hare Krishna, Chitra Mataji, please continue, Mataji. Hare Krishna, Mataji. Sorry. Yeah, Mataji. From 30? Yes, Mataji, please. Gamavisya च भूतानि धारयाम्यहम् ओजसा पुष्णामि चौदशि सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मतस्मृतिर्ज्ञानम् अपोहनं च वेदैश्च सर्वैरहम् एव वेद्योः वेदान्तकृत् वेदवित् एव चाहम् दैवी बहुपुरुषः लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्य उदाहृतः यो लोकत्रयम् आविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरम् आतितोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोकवेदे च प्रसिद्धः पुरुषोत्तमः यो मा एवम् असम्मूढः जनाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदम् उक्तम् मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Krishna, Hare Hare, Hare. Hare Krishna.
Hare Krishna Mataji. Hare Krishna Mataji. Oh, shall I start? Yes, Mataji, please. Om Shri Paramatmane Namaha. Ata Shodashodhyayah. Shri Bhagavan Uvacha. Abhayam Satta Samshodhir. Jnana Yoga Vyavastitihi. Danam Damascha Yagyascha. Swadhyayastapa Arjavam. Ahimsa Satyam Tyaga Shantirapaishunam. Daya Bhuteshwalo Lupvam. Mardavam Hirachapalam. Tejachama Griti Shaucham. Adroho Nati Manita. Bhavanti Sampatam Devim. Abhijatasya Bharata. Dambo Darpo Vimanascha. Krodha Parushyameva cha. Ajnanam chapi jatasya. Partha Sampadam Asurim. Devi Sampat Vimokshaya. Nibandhaya Surimata. Ma Shucha Sampadan Devim. Abhijatosi Pandava. Dau Bhuta Sargau Lokesmin. Deva Asura cha. Devo Vistarasha Prokta. Asuram Partha Me Shrunu. Pravritim cha Nivritim cha. Janana Vidurasuraha. Na Shaucham na Pichacharo. Na Satyam Teshu Vidyate. Asatyam Apratishtam Te. Jagadahuranishwaram. Aparaspara Sambhutam. Kimanyat Kamahaitukam. Etam Drishtim Avashtabhya. Nashtatmanolpabuddhayah. Prabhavantyugra Karmana. Chayaya Jagato Hitaha. Kamamasritya Dushpuran. Dambamana Madhanvitaha. Mohat Grihitva Satgrahan. Pravartante Shuchivrataha. Chintama Parimeyancha. Pralayantam Upashitaha. Kamopabhoga Parama. Etavaditi Nishchitaha. Asha Pasha Shatair Baddha. Kama Krodha Parayanaha. Ihante Kama Bhogatam. Anya Yenartha Sanjayan. Idamadhyamaya Labdam. Imam Prapse Manoratam. Idamastidamapi me. Bhavishyati Punardhanam. Asau Maya Hrita Shatru. Hanishye Chaparanapi. Ishwarohamaham Bhogi. Siddhoham Balavan Sukhi. Adyopi Janavanasmi. Konyosti Sadrisho Maya. Yakshe Dasyami Modishya. Ityagana Vimohitaha. Aneka Chitta Vibranta. Mohajala Samavrittaha. Prasakta Kama Bhogeshu. Patanti Narakeshu Chau. Atma Sambhavita Stabda. Dhanamana Madanvitaha. Yajante Nama Yagyaiste. Dambena Vidhi Purvakam. Ahankaram Balam Darpam. Kamam Krodam Cha Samsitaha. Mamatma Paradeheshu. Pradvishantopya Suyakaha. Tanaham Dishatakruran. Sansareshu Naradaman. Chipamya Jastramashuban. Asurishveva Yonishu. Asurim Yonima Pannam. Muda Janmani Janmani. Mama Prapyaiva Kaunteya. Tato Yantyadamam Gatim. Trividam Narakasyedam. Dwaram Nasanamatmanah. Kama Krodastata Lobas. Tasmate Tatrayam Tyajet. Etair Vimuktas Kaunteya. Tamo Dvarai Stribirnarah. Acharatyatmana Sheyas.
ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् चात्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद्विभाग योगो नाम षोडशोऽध्यायः। सर्वं कृष्णार्पणमस्तु। कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण राम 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 हरे Hare Hare Jai Shri Mataji. Hare Krishna Mataji. Shall I start, Mataji? Please, Mataji, yes. Om Shri Krishna Paramatmane Namaha. Srimad Bhagavad Gita Atha Saptadashodhyayah Kshatriya Vibhaga Yoga. Arjuna Vacha Ye Shastra Vidim Udrajya Yajante Shattayanvitaha Esham Nishtaduka Krishna Vatpamakorata Samaha Shri Bhagavanu Vacha Trivita Bhavati Shratta Ekinam Swasvabhavata सात्विकी राजसी चैव तामसी चेदितां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत सत्तामयोऽयं पुरुषो यो यश्रद्ध च एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः वेदान् बोधकनां चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते एतभोजनाः तम्बाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं क्रोधक्रामम् अचेतसः मां दैवान्तशरीरस्थं तान् विद्य आशुरनिश्चयान् आहारस्तभिसर्गस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु आयुषत्वबलारोग्य सुखप्रीति विवर्तनाः तस्यास्तिक्तातिराहत्या आहारा सात्विकप्रियाः कट्फलं नलवनात्पुष्ण तीक्ष्णरुक्षविदायिनः आहारा राजसश्रेष्ठा दुग्धशोकामयव्रताः यादयामं ततरसं पूरिपर्युक्षितं च यत् उच्छिष्टम् अभिसामीत्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञो विदिदिष्टो य युज्यते यष्टव्यम् एवेति मनः समादाय च सात्विकः अभिचन्ताय तु बलं सम्पातम् अभिचैव यत् युज्यते परदस्तेष्ट तद्यज्ञं विद्धि राजसं विधिहीनम् अष्टुष्टानं तन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिषक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यम् अहिंसा च शारीरं तव उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाक्मयं तव उच्यते मनःप्रसादसौम्यत्वं मौनम् आत्मविनिग्रहः भावसंसुत्य इत्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिषक्षते तत्कारमानभूजार्थं तपोतम्बेन चैव यत् क्रियते तदिगप्रोक्तं राजसं चलमध्रुवम् ऊढक्राकेनात्मनो यत् पीडया क्रियते तपः परस्यो साधनार्थं वा तत्तामसमुदाकृतम् दातव्यम् इति यत्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तत्तानं सात्विकं कृतं यत् प्रत्युपकारार्थं फलं उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तत्तानं राजसंस्कृतम् अदे च काले यत्दानं
अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसम् उदाकृतम् ॐ तत्सत् इति निर्देशो ब्रह्मणः त्रिविधस्त्रितः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मात् ओमित् उदाकृत्य यज्ञदानतपक्रियाः प्रवर्त्यन्ते विधानोक्ताः सततं ब्रह्मवादिनां तत्तित् अनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रिया च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः तद्भावे साधुभावे च तत्तित् प्रयुज्यते तजस्ये कर्मणि तथा ससप्तपार्थयुज्यते यज्ञे तपसि दाने च त्रिविशत् इति चोच्यते कर्म चैव तत् अर्थीयं तत्तित् एवाभिधीयते अश्रद्धतया हुतं तत्तं तपस्तप्तं कृतं च यत् असत् इत्युच्यते पार्थ न च तत्प्रेत्य नो हि गा ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दत्तात्रेय विभागयोः नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण हरे राम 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 हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे हरे राम कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे Hare Krishna Mataji. Shall I start Mataji? Yes, Hare Krishna. Mataji. Hare Krishna. Om Namo Bhagavate Vasudevaya. Sri Krishna Paramatmane Namaha. Atah Astadashodhyayah. Moksha Sannyasa Yogaha. Arjuna Uvacha. Sannyasasya Mahabaho. Tattvamischami Veditum. Tyagasya cha Hrishikesha. Pradhakeshi Vishudhanaha. Sri Bhagavan Uvacha. Kamyanam Karmanam Nyasam. Sannyasam Kavayo Viduhu. Sarva Karma Palatyagam. Prahustyagam Vichakshanaha. त्याज्यं दोषवदेत्येके कर्म प्राहुर्मनीषिणः यज्ञज्ञानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानः तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एत्यानपि तु कर्माणि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणोऽन्योपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायाक्लेशभयात् त्यजेत् न कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावीश्चिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृताञ्चे प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कथा करणं च पृथक्विदं विविधाश्च पृथक् चेष्टा दैवतं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः न स पश्यति कृतबुद्धित्वान् पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते अत्वापि न इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञात त्रिविधा कर्म चोदना करणं कर्म कर्तेति
त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णवदेकस्मिन् कार्ये सत्तमहैतुकम् अधत्वर्थवदल्पञ्च तत्तामसमुदाहृतं नियतं संगरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सु वा कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सु वा कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो नहंवादी धृत्युत्साह समन्वितः सिद्ध्य सिद्धो निर्विकारः कर्ता सात्विक उच्यते रागे कर्मफल प्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षा शोक समन्वितः कर्ता राजस प्रविकीर्तितः अयुक्त प्राकृतः स्तब्धः शतो नैस्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसीम् अधर्मं धर्ममिति या मन्यते सा तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्म कामार्थान् धृत्या धारयति धृतिः सा पार्थ राजसीम् यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसीम् सुखं त्रिधानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् भ्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धि प्रसादजं विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्कृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि वेदेषु वा पुनः सत्वं प्रकृत्यै मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यस्य सिद्धिं विन्दति मानवः श्रेयोन् स्वधर्मो विगुणः परधर्मात् स्वनिष्ठितात् स्वभावं
कुर्वान्नाप्नोति सहजं कर्म कौन्तेय स्वदेशमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धि सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैन कौन्तेय निष्प्राज्ञातस्य यो परा बुद्ध्या विशुद्धया युक्तो ध्युत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषव्युदस्य च विविक्तसेवी लघ्वासि यतवाक्काय मानसः ज्ञानपरो यो नित्यं वैराग्यं सम्पाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या माम् अभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत् त्वमहङ्कारात् न श्रोष्यति न विनङ्क्ष्यति यदमहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यावसोऽसि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया त्वमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसे शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यद्गुह्यतरं मया विमृश्येव शेषेण यदेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच्य कदाचन न शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि सर्वां कृत्वा मामे वैश्यत्य संशयः न च तस्मात् मनुष्येषु कस्मिन् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्वेष्यते च य इमं धर्म्यं संवादमायुपयो ज्ञानयज्ञेन तेनाहं तिष्ठस्यामीति मे मतिः श्रद्धावान् अनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कश्चिदेत्र श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य
संवादम् इदम् अद्भुतं केशवार्जुनयो पुण्यं कृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् कृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवा नीतिर्मतिर्मम। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण हरे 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 राम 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 हरे हरे। सर्वं श्री कृष्णार्पणमस्तु। हरे कृष्ण माताजी।